सात्विकस्मरणम्। सुप्रभातं भवतु मे मुकुन्दस्य प्रसादतः। स्मरामि सर्वलोकेभ्यो वैष्णवेभ्यश्च मङ्गलम्। क्षमा सत्यं दया शान्तिर्वैराग्यं ज्ञानमेव च। भक्तिर्गोविन्दपादाब्जे भवन्त्वस्मिन् दिने मम। आगच्छन्तु महात्मानः साधवो दीनवत्सलाः। येषां दर्शनमात्रेण कृष्णभक्तिः प्रजायते। जपो यज्ञश्च दानं च पूजा संसेवनं सतां। श्रवणं कीर्तनं ध्यानं प्रवर्तन्तां यथाविधि। अभद्राणि विनश्यन्तु मङ्गलानि भवन्तु मे। मधुसूदनपादाब्जे स्मृतिरस्तु सदा मम। दुष्टसङ्गो मा भवता चिन्ताशोकप्रदायकः। येषां सङ्गममात्रेण श्रद्धा सद्यो विनश्यति। अस्मिन् दिने विनश्यन्तु चिन्ता दुःखमपस्मृतिः। विद्या वीर्यं च शौर्यं च तेजोवर्चो भवन्तु मे। सप्तश्लोकानि मां भक्त्या प्रातरुत्थाय यः पठेत् तस्य गोविन्दपादाब्जे भवेत् प्रेम शुभप्रदम्। सद्गुरु महाराज